आत्मसमर्पणं कीलकं न्यासक अस्य श्रीकीलकसूत्रमहामन्त्रस्य विशुद्धज्ञानऋषिः अनुष्टुप्छन्दः श्रीचण्डिकादेवता शाम्बीजं क्लीं शक्तिः क्लूं कीलकं श्रीचण्डिकाप्रसाद सिद्ध्यर्थे जपे विनियोगः विशुद्धज्ञानदेगाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद् विजानीयान् मन्त्राणाम् अभिकीलकं शोभिक्षेमम् अवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येन सर्वम् उच्चाटनादिकं समग्रान् अभिषेच्यन्ति लोकासङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवम् इतं सुपं स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारसक समाप्तिर्न च पुण्यस्य तां यदावन् नियन्त्रणां शोभिक्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः तथादि प्रतिकृत्नादि नान्यदैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायैनां नित्यं जपति संस्फुटं शशितशगणशोभी गन्धर्वो जायदेवने न चैवाप्यटतस्तस्य भयं क्वापि जायते नाल्पमृत्युवशं याति मृदो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य गुर्वीत ह्यगुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत् प्रसादेन तेन चाप्यमिदं सुपं शनैस्तु जाप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि तदप्रारभ्य मेव तत् ऐश्वर्यं यत् प्रसादेन सौभाग्यारोग्य सम्पदः शत्रुहानि वरो मोक्षक स्तूयते सान किं जनैः इति कीलकस्तोत्रं समाप्तं सर्वं जगदम्बा अर्पणमस्तु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी
नमोऽस्तु ते।